अथा सन्धिः इको यणचि इकः स्थाने यण स्यादचि संहितायां विषये सुधी उपाश्य इति स्थिते तस्मिन्निति निर्दिष्टे पूर्वस्य सप्तमीनिर्देशेन विधीयमानं कार्यं वर्णान्तरेणाव्यवहितस्य पूर्वस्य बोध्यम् स्थानेतरतमह प्रसंगे सति सदृशतम आदेशस्यत सुद्य उपास्य इति जाते अनचिच अच्छा आच परस्य यरो द्वे वास्तुनत्वचि इति धकारस्य द्वित्वेन सुद्य उपास्य इति जाते झलां जश झशि स्पष्टम् इति पूर्वधकारस्य दकारः संयोगान्तस्य लोपः संयोगान्तं यत्पदं तदन्तस्य लोपः स्यात् अलोन्त्यस्य षष्ठीनिर्दिष्टोऽन्त्यस्याल् आदेशः स्यात् इति यलोपे प्राप्ते यणः प्रतिषेधो वाच्यः सुध्युपास्यः मध्वरिः धात्रं सः लाकृतिः एचो क्रमात् अय अव आय आव एते स्वुरचि यथासङ्ख्यमनुदेशः समानां समसम्बन्धिविधिर्यथासङ्ख्यं स्यात् हरये विष्णवे नायकः पावकः वान्तो यिप्रत्यये यकारादौ प्रत्यये परे औ दौतो ओ दौतो रव आव एतौ स्तः गव्यम् नाव्यम् अध्वपरिमाणे च गव्यूतिः अदेङ्गुणः अत एङ् गुणसंज्ञः स्यात् तपरस्तत्कालस्य तः परो यस्मात् स च तात्परश्चोच्चार्यमाणसमकालस्यैव संज्ञा स्यात् आद्गुणः अवर्णादचिपरे पूर्वपरयोरेको गुण आदेशः स्यात् उपेन्द्रः गङ्गोदकम् उपदेशे जनुनासिक इत् उपदेशेऽनुनासिको जित्संज्ञः स्यात् प्रतिज्ञानुनासिक्याः पाणिनीयाः सूत्रस्थावर्णेन सहोच्च सहोच्चार्यमाणो रेफोरलयोः संज्ञा उरणरपरः ऋ इति त्रिंशतस्थञ्ेत्युक्तं तत्स्थाने योण सरपरः सन्नेव प्रवर्तते कृष्णर्द्धिः तवल्कारः लोपः शाकल्यस्य अवर्णपूर्वयोः पदान्तयोर्यवयोर्लोपोवासि परे पूर्वत्रासिद्धं सपादसप्ताध्यायींप्रति त्रिपाद्यसिद्धा त्रिपाद्यामपि पुरं पूर्वम्प्रति परं शास्त्रमसिद्धं हर इह हर इह विष्ण इह विष्णविह वृद्धिरादैच् आदैच्च वृद्धिसंज्ञः स्यात् वृद्धिरेचि आदेचि परे वृद्धिरेकादेशः स्यात् गुणापवादः कृष्णैकत्वम् गङ्गौघः देवैश्वर्यं कृष्णौत्कण्ठ्यम् यत्तेधत्यूट्सु चप, परे वृद्धि रेखा देशस्यात उपैति उपैधते पृष्ठौहह एजाद्योह किं उपेतह मा भवान् प्रेदिधत् अक्षादूहिण्याम उपसंख्यानम् सेना प्रादूहोढोढै प्रादूहोढोढै शैशेषु प्रौहह प्रौढह प्रौढिहि प्रेशह प्रैष्यः ऋते च तृतीयासमासे सुखेन ऋतः सुखार्तः तृतीयेति किं परमर्तः प्रवत्सतरकम्बलवसनार्णदशानामृणे प्रार्णं वत्सतरार्णम् इत्यादि उपसर्गाः क्रियायोगे प्रादयः क्रियायोगे उपसर्गसंज्ञाः प्र परा अप सम अनु अव निस निर दुस दुर वि आंग नि अधि अपि अति सु उत अभि प्रति परि उप एते प्रादयः भूवादयो धातवः क्रियावाचिनो भादयो धातुसंज्ञाः स्युः उपसर्गाद्धृतिधातौ अवर्णान्तादुपसर्गादृकारादौ धातौ परे वृद्धिरेकादेशः स्यात् प्रार्थति एङि पररूपम् आदुपसर्गात् एङादौ धातौ पररूपमेकादेशः स्यात् प्रेजते उपोषति अचोन्त्यादिटि अचां मध्येयोऽन्त्यः स आदिर्यस्य स्यात् शकन्ध्वादिसु पररूपं वाच्यं तच्चटेः शकन्धुः कर्कन्धुः मनीषा आकृतिगणोऽयं मार्तण्डः ओमाङोश्च ओमि आङि चात्परे पररूपमेकादेशः स्यात् शिवायों नमः शिव एहि अन्तादिवच्च योऽयमेकादेशः සපර්වශ්‍යාන්ත පරශ්‍යාදිවත ශිවේහි අකස්සවරණයේ දිර්ඝහා අ සවරණචි පරේපුूර්व පරයෝ, දිර්ඝ ඒකා දේශස්්‍යාත දैත්‍යාරිහි ශ්‍රී සහ විෂ්ණුදයහ හෝත්‍රී කාරහා ඒඟ පදාන්තාදති පදන්තාදංගෝති පරේපුूර්වරූපමේකා දේශස්්‍යාත හරේව විෂ්णෝව सर्वत्र विभाषागोः लोके वेदे च ञङन्तस्य गोरिति वा प्रकृतिभावः पदान्ते गो अग्रं गोग्रम् गो एङन्तस्य किं चित्रग्वग्रं पदान्ते किं गोः सर्वस्य इति प्राप्ते ङिच्च ङिदनेकालप्यन्त्यस्यैव स्यात् अवंस्फोटायनस्य पदान्ते एङन्तस्य वाचि गवाग्रं गोग्रं पदान्ते किं गवि इन्द्रे च गोरवं स्यादिन्द्रे गवेन्द्रः दूराद्धूते च दूराद सम्बोधने वाक्यस्य टेः प्लुतो वा प्लुतप्रगृह्याचि नित्यम् एतेऽचि प्रकृत्या स्युः आगच्छकृष्ण अत्र गौश्चरति ईदूदेद्वचनं प्रगृह्यम् ईदूदेदन्तं द्विवचनं प्रगृह्यं स्यात् एतौ विष्णु इमौ गङ्गे अमू अदसोमात् अस्मात्परावीदूतौ प्रगृह्यौ स्तः अमी ईशाः रामकृष्णावमू आसाते मात्किम् चादयो सत्वे अद्रव्यार्थाद निपता स्यु प्रादय एते तथा निपातका एकोच निपात आंगर्ज प्रगृ्य सैत उमेश्यस्मणरंगित आवंसे आल तत्त् आ उष्ण आ एवं किलतत ईषदूष्णम् ओष्णम् ओत् ओदन्तो निपातः प्रगृह्यः स्यात् अहो ईशाः सम्बुद्धौ शाकल्यस्येतावनार्षे संबुद्धिनिमित्तक ओकारो वा प्रगृह्यो वैदिके इतो परे विष्णो इति विष्ण इति विष्णविति विष्ण मय उयो वो वा मयः परस्य उयो वो वा, वाचि किम उक्तं किम उक्तं इको सवर्णे शाकल्यस्य ह्रस्वश्च पदान्ता इको ह्रस्वा वा शुहु असवर्णेचि ह्रस्वविधि सामर्थ्यान स्वरसंधिः चक्रअत्र चक्रत्र पदान्ता किम पदान्ता इति किम गौर्यौ अचोरहाभ्याम द्वे अचःपराभ्यां रेफहकाराभ्यां परस्य यरो द्वेवास्तः गौर्यौ न समासे वाप्यश्वः ऋत्यकः ऋतिपरे पदान्ता अकः प्राग्वद्वा ब्रह्म ऋषिः ब्रह्मर्षिः पदान्ताः किम् आर्च्छत् इत्यत्सन्धिः